महादेव उवाच। प्रीता भैरवो देवो नमो वै भैरवाय च। देवेशि देहरक्षर्थं कारणं कथ्यता ध्रुवम्। प्रियन्ते साधकायेन विना श्मशानभूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च। शृङ्गीसलीलभद्रेषु ज्वरादिव्याधिवह्निषु। देव्युवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभम्। गोपनीयं प्रयत्नेन मातृका जारजो यथा। ॐ ॐ। अस्य श्रीबटुकभैरवकवचस्य आनन्दभैरवऋषिस्त्रिष्टुप् छन्दः। श्रीबटुकभैरवो देवता बं बीजं हीमु शक्तिः। ॐ बटुकायेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः। ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः। पातु मां बटुको देवो भैरव। सर्वकर्मसु पूर्वस्यामसिताङ्गो मा दिशि रक्षतु सर्वदा। आग्नेयाञ्चरुरुः पातु दक्षिणे चण्डभैरवः। नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे। वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः। भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा। संहार भैरवः पायादीशान्यां च महेश्वरः। ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः। सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः। वामदेवो वनान्ते च वने घोरस्तथावतु। जले तत्पुरुषः पातु स्थले ईशान एव च। डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः। हाकिनी पुत्रकः पातु दारांस्तु लाकिनीसुतः। पातु शाकिनिका पुत्रः सैन्यं वैकालभैरवः। मालिनी पुत्रकः पातु पशूनश्वान् गजांस्तथा। महाकालोऽवतु क्षेत्रं श्रियं मे सर्वतो गिरा। वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा। एतत्कवचमीशाना तव स्नेहात् प्रकाशितं। नाख्येयं नरलोकेषु सारभूतं सुरप्रियं। यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभम्। न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर। यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल। अनेन कवचेनैरक्षां कृत्वा विचक्षणः। विचरन्यत्र कुत्रापि न विघ्नैः परिभूयते। मन्त्रेण रक्षते योगी कवचं रक्षकं यतः। तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसाम्। भूर्जैरम्भात्वचि वापि लिखित्वा विधिवत् प्रभो। कुङ्कुमेनाष्टगन्धेन गोरोचनैश्च केसरैः। धारयेत् पाठायेद्वापि सम्पठेद्वापि नित्यशः। सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा। सततं पठ्यते यत्र तत्र भैरवसंस्थितिः। न शक्नोमि प्रभावं वैकवचस्यास्य वर्णितुम्। नमो भैरवदेवाय सर्वभूताय वै नमः। नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः। इति श्रीहरिकृष्णनिर्मिते बृहज्योतिषार्णवे धर्मस्कन्धे उपासनास्तवके श्रीबटुकभैरवोपासनाध्याये भैरवतन्त्रे देवीरहस्योक्तं श्रीबटुकभैरवकवचनिरूपणम्। महादेव उवाच। प्रीता भैरवो देवो नमो वै भैरवाय च। देवेशि देहरक्षर्थं कारणं कथ्यता ध्रुवम्। प्रियन्ते साधकायेन विना श्मशानभूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च शृङ्गीसलीलभद्रेषु ज्वरादिव्याधिवह्निषु। देव्युवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभम्। गोपनीयं प्रयत्नेन मातृका जारजो यथा। ॐ ॐ। अस्य श्रीबटुकभैरवकवचस्य आनन्दभैरवऋषिस्त्रिष्टुप् छन्दः श्रीबटुकभैरवो देवता बं बीजं हीमुशक्तिः। ॐ बटुकायेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः। ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरव। सर्वकर्मसु पूर्वस्यामसिताङ्गो मा दिशि रक्षतु सर्वदा। आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः। नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे। वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः। भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा। संहार भैरवः पायादीशान्यां च महेश्वरः। ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः। सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः। वामदेवो वनान्ते च वने घोरस्तथावतु। जले तत्पुरुषः पातु स्थले ईशान एव च। डाकिनी पुत्रकः पातु पुत्रान् मे सर्वथ प्रभुः। हाकिनी पुत्रकः पातु दारांस्तु लाकिनी सुतः। पातु शाकिनिका पुत्रः सैन्यं वैकालभैरवः। मालिनी पुत्रकः पातु पशूनश्वान् गजांस्तथा। महाकालोऽवतु क्षेत्रं श्रियं मे सर्वतो गिरा। वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा। एतत्कवचमीशाना तव स्नेहात् प्रकाशितं। नाख्येयं नरलोकेषु सारभूतं सुरप्रियं। यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभम्। न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर। यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल। अनेन कवचेनैररक्षां कृत्वा विचक्षणः। विचरन्यत्र कुत्रापि न विघ्नैः परिभूयते। मन्त्रेण रक्षते योगी कवचं रक्षकं यतः। तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसाम्। भूर्जे रम्भात्वचि वापि लिखित्वा विधिवत् प्रभो। कुङ्कुमेनाष्टगन्धेन गोरोचनैश्च केसरैः। धारयेत् पाठायेद्वापि सम्पठेद्वापि नित्यशः। सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा। सततं पठ्यते यत्र तत्र भैरवसंस्थितिः। न शक्नोमि प्रभावं वैकवचस्यास्य वर्णितुम्। नमो भैरवदेवाय सर्वभूताय वै नमः। नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः। इति श्रीहरिकृष्णनिर्मिते बृहज्योतिषार्णवे धर्मस्कन्धे उपासनास्तवके श्रीबटुकभैरवोपासनाध्याये भैरवतन्त्रे देवीरहस्योक्तं श्रीबटुकभैरवकवचनिरूपणम्। महादेव उवाच। प्रीतां भैरवो देवो नमो वै भैरवाय च। देवेशि देहरक्षर्थं कारणं कथ्यता ध्रुवम्। प्रियन्ते साधकायेन विना श्मशानभूमिषु रणेषु चातिघोरेषु महामृत्युभयेषु च शृङ्गीसलीलभद्रेषु ज्वरादिव्याधिवह्निषु। देव्युवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभम्। गोपनीयं प्रयत्नेन मातृकाजारजो यथा। ॐ ॐ। अस्य श्रीबटुकभैरवकवचस्य आनन्दभैरवऋषिस्त्रिष्टुप् छन्दः श्रीबटुकभैरवो देवता बं बीजं हीमुशक्तिः। ॐ बटुकायेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः। ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरव। सर्वकर्मसु पूर्वस्यामसिताङ्गो मा दिशि रक्षतु सर्वदा। आग्नेयाञ्चरुरुः पातु दक्षिणे चण्डभैरवः। नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे। वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः। भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा। संहार भैरवः पायादीशान्यां च महेश्वरः। ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः। सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः। वामदेवो वनान्ते च वने घोरस्तथावतु। जले तत्पुरुषः पातु स्थले ईशान एव च। डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः। हाकिनी पुत्रकः पातु दारास्तु लाकिनीसुतः। पातु शाकिनिका पुत्रः संयम वैकालभैरवः। मालिनी पुत्रकः पातु पशूनश्वान् गजांस्तथा। महाकालोऽवतु क्षेत्रं श्रियं मे सर्वतो गिरा। वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा। एतत्कवचमीशाना तव स्नेहात् प्रकाशितं। नाख्येयं नरलोकेषु सारभूतं सुरप्रियं। यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभम्। न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर। यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल। अनेन कवचेनैरक्षां कृत्वा विचक्षणः। विचरन्यत्र कुत्रापि न विघ्नैः परिभूयते। मन्त्रेण रक्षते योगी कवचं रक्षकं यतः। तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसाम्। भूर्जे रम्भात्वचि वापि लिखित्वा विधिवत् प्रभो। कुङ्कुमेनाष्टगन्धेन गोरोचनैश्च केसरैः। धारयेत् पाठायेद्वापि सम्पठेद्वापि नित्यशः। सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा। सततं पठ्यते यत्र तत्र भैरवसंस्थितिः। न शक्नोमि प्रभावं वैकवचस्यास्य वर्णितुम्। नमो भैरवदेवाय सर्वभूताय वै नमः। नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः। इति श्रीहरिकृष्णनिर्मिते बृहज्योतिषार्णवे धर्मस्कन्धे उपासनास्तवके श्रीबटुकभैरवोपासनाध्याये भैरवतन्त्रे देवीरहस्योक्तं श्रीबटुकभैरवकवचनिरूपणम्। महादेव उवाच। प्रीता भैरवो देवो नमो वै भैरवाय च। देवेशि देहरक्षर्थं कारणं कथ्यता ध्रुवम्। प्रियन्ते साधकायेन विना श्मशानभूमिषु। रणेषु चातिघोरेषु महामृत्युभयेषु च शृङ्गीसलीलभद्रेषु ज्वरादिव्याधिवह्निषु। देव्युवाच कथयामि शृणु प्राज्ञ बटुककवचं शुभम्। गोपनीयं प्रयत्नेन मातृकाजारजो यथा। ॐ ॐ। अस्य श्रीबटुकभैरवकवचस्य आनन्दभैरवऋषिस्त्रिष्टुप्छन्दः श्रीबटुकभैरवो देवता बं बीजं हीमुशक्तिः। ॐ बटुकायेति कीलकं ममाभीष्टसिद्ध्यर्थे जपे विनियोगः। ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां बटुको देवो भैरव। सर्वकर्मसु पूर्वस्यामसिताङ्गो मा दिशि रक्षतु सर्वदा। आग्नेयां चरुरुः पातु दक्षिणे चण्डभैरवः। नैऋत्यां क्रोधनः पातु उन्मत्तः पातु पश्चिमे। वायव्यां मां कपाली च नित्यं पायात् सुरेश्वरः। भीषणो भैरवः पातु उत्तरास्यां तु सर्वदा। संहार भैरवः पायादीशान्यां च महेश्वरः। ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः। सद्यो जातस्तु मां पायात् सर्वतो देवसेवितः। वामदेवो वनान्ते च वने घोरस्तथावतु। जले तत्पुरुषः पातु स्थले ईशान एव च। डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः। हाकिनी पुत्रकः पातु दारांस्तु लाकिनीसुतः। पातु शाकिनिका पुत्रः सैन्यं वैकालभैरवः। मालिनी पुत्रकः पातु पशूनश्वान् गजांस्तथा। महाकालोऽवतु क्षेत्रं श्रियं मे सर्वतो गिरा। वाद्यं वाद्यप्रियः पातु भैरवो नित्यसम्पदा। एतत्कवचमीशाना तव स्नेहात् प्रकाशितं। नाख्येयं नरलोकेषु सारभूतं सुरप्रियं। यस्मै कस्मै न दातव्यं कवचं सुरदुर्लभम्। न देयं परिशिष्येभ्यो कृपणेभ्यश्च शङ्कर। यो ददाति निषिद्धेभ्यः सर्वभ्रष्टो भवेत् किल। अनेन कवचेनैररक्षां कृत्वा विचक्षणः। विचरन्यत्र कुत्रापि न विघ्नैः परिभूयते। मन्त्रेण रक्षते योगी कवचं रक्षकं यतः। तस्मात् सर्वप्रयत्नेन दुर्लभं पापचेतसाम्। भूर्जे रम्भात्वचि वापि लिखित्वा विधिवत् प्रभो। कुङ्कुमेनाष्टगन्धेन गोरोचनैश्च केसरैः। धारयेत् पाठायेद्वापि सम्पठेद्वापि नित्यशः। सम्प्राप्नोति फलं सर्वं नात्र कार्या विचारणा। सततं पठ्यते यत्र तत्र भैरवसंस्थितिः। न शक्नोमि प्रभावं वैकवचस्यास्य वर्णितुम्। नमो भैरवदेवाय सर्वभूताय वै नमः। नमस्त्रैलोक्यनाथाय नाथनाथाय वै नमः। इति श्रीहरिकृष्णनिर्मिते बृहज्योतिषार्णवे धर्मस्कन्धे उपासनास्तवके श्रीबटुकभैरवोपासनाध्याये भैरवतन्त्रे देवीरहस्योक्तं श्रीबटुकभैरवकवचनिरूपणम्।